ॐ श्री परमात्मने नमः। श्रीमद्भगवद्गीता अथ चतुर्थोऽध्यायः। ज्ञानकर्मसन्न्यासयोगः। श्रीभगवानुवाच। इमौ विवस्वते योगं प्रोक्तवानहमव्ययम् विवस्वान्मनवे प्राह मुनिरीक्ष्वाकवे ब्रवीत्। एवं परम्परा प्राप्तम् इमौ राजर्षयो विदुः सकाले नेह महता योगो नष्टः परन्तप। स एवायं मया तेद्य योगः प्रोक्तः पुरातनः। भक्तोऽसि मे सुख चेति रहस्यं हेतदुत्तमम्। अर्जुन उवाच। अपरं भवतो जन्म परं जन्म विवस्वतः कथमेतद्विजानीयम् त्वमादौ प्रोक्तवानिति। श्रीभगवानुवाच। बहूनि मे व्यतीतानि जन्मानि तव चार्जुन तान्यहौ वेद न सर्वाणि न तौ वेत्थ परन्तप। अजोऽपि व्ययात्मा भूतानामीश्वरोऽपि सन् प्रकृतिं स्वामधिष्ठाय सम्भवाम्यात्ममायया। यदा यदा हि धर्मस्य ग्लानिर्भवति भारत अभ्युत्थानम् अधर्मस्य तदात्मानं सृजाम्यहम्। परित्राणाय साधूनां विनाशय च दुष्कृतां धर्म संस्थापनार्थाय सम्भवामि युगे युगे। जन्म कर्म च मे दिव्यं ये वै यो वेत्ति तत्त्वतः। त्यक्त्वा देहं पुनर्जन्म नैति मामेति सोऽर्जुन। वीतरागभयक्रोधाः मन्मया मामुपाश्रिताः बहवो ज्ञानतपसा पूता मद्भावमागताः। ये यथा मां प्रपद्यन्ते तांस्तथैव भजाम्यहम्। मम वर्त्मानुवर्तन्ते मनुष्याः पार्थ सर्वशः। काङ्क्षतः कर्मणां सिद्धिं यजन्त इह देवताः। क्षिप्रं हि मानुषे लोके सिद्धिर्भवति कर्मजा। चातुर्वर्ण्यं यदा सृष्टिं गुणकर्मविभागशः तस्य कर्तारमपि मां विद्यकर्तारमव्ययम्। न मां कर्माणि लिम्पन्ति न मे कर्मफले स्पृहा इति मायोऽभिजानाति कर्मभिर्न स बध्यते। एवं ज्ञात्वा कृतं कर्म पूर्वैरपि मुमुक्षुभिः कुरु कर्मैव तस्मात् त्वं पूर्वैः पूर्वतरं कृतम्। किं कर्म किमकर्मेति कवयोऽप्येतमोहिताः। तत्ते कर्म प्रवक्ष्यामि यज्ज्ञात्वा मोक्षसे शुभात्। कर्मणो ह्यपि बोधव्यं बोधव्याञ्च विकर्मणः अकर्मणश्च बोधव्यं गहना कर्मणो गतिः। कर्मण्यकर्म यः पश्येत् अकर्मणि च कर्म यः स बुद्धिमान् मनुष्येषु स युक्तः कृत्स्नकर्म कृत्। यस्य सर्वे समारम्भाः कामसङ्कल्पवर्जिताः ज्ञानाग्निदग्धकर्माणां तमाहुः पण्डितं बुधाः। त्यक्त्वा कर्मफला सङ्घं नित्यतृप्तो निराश्रयः। कर्मण्यभिः प्रवृत्तोऽपि नैव किञ्चित् करोति सः। निराशीर्यत चित्तात्मा त्यक्तसर्वपरिग्रहः। शारीरं केवलं कर्म कर्मानाप्नोति किल्बिषम्। यदृच्छालाभसन्तुष्टः द्वन्द्वातीतो विमत्सरः। समसिद्धावसिद्धौ च कृत्वापि न निबध्यते। गतसङ्घस्य मुक्तास्य ज्ञानावस्थितचेतसः। यज्ञात्वा चारतः कर्म समग्रं प्रविलीयते। ब्रह्मणार्पणं ब्रह्महविः ब्रह्माग्नौ ब्रह्मणाहुतं ब्रह्मैव तेन गन्तव्यं ब्रह्मकर्म समाधिना। दैवमेवापरे यज्ञं योगिनः पर्युपासते। ब्रह्माग्नावपरे यज्ञं यज्ञेनैवोपजुह्वति। श्रोतादीनीन्द्रियाण्यन्ये संयमाग्निषु जुह्वति। शब्दावान् विषयानन्ये इन्द्रियाग्निषु जुह्वति। सर्वाणीन्द्रिया कर्माणि प्राणकर्माणि चापरे। आत्मसंयमयोगाग्नौ जुह्वति ज्ञानदीपिते। द्रव्ययज्ञास्तपो यज्ञाः योगयज्ञस्तथा परे। स्वाध्यायज्ञायज्ञाश्च यतयज्ञः संशितव्रतौ। आपने जुह्वति प्राणं प्राणे पानं तथा परे। प्राणापानगतिरुद्ध्वा प्राणायामपरायणाः। अपरे नियताहाराः प्राणान् प्राणेषु जुह्वति। सर्वेऽप्येते यज्ञविदः यज्ञक्षपितकल्मषाः। यज्ञशिष्टामृतभुजः यान्ति ब्रह्म सनातनम्। नायल्लोकोऽस्त्य यज्ञस्य कुतस्तोऽन्यः कुरुत्सत्तमाम्। एवं ब्रह्मविदा यज्ञाः वितता ब्रह्मणो मुखे। कर्मजान् विद्धितान् सर्वान् एवं ज्ञात्वा विमोक्षसे। श्रेयान् द्रव्यमयाद् यज्ञात् ज्ञानयज्ञाः परन्तप। सर्वान् कर्माखिलं पार्थ ज्ञाने परिसमाप्यते। तद्विद्धि प्रणिपातेन परिप्रश्नेन सेवया। उपदेक्षन्ति ते ज्ञानं ज्ञानिनस्तद्दर्शिनः। यज्ञात्वा न पुनर्मोहं एवं यास्यसि पाण्डव। येन भूतान्यशेषेण द्रक्ष्यस्यात् मन्युथो मयि। अपि चेदसि पापेभ्यः सर्वेभ्यः पापकृत्तमः। सर्वान् प्लवेनैव वृजिनं सन्तरिष्यसि। यथैधांसि समिद्धोऽग्निः भस्मात् कुरुतेऽर्जुन। ज्ञानाग्निः सर्वकर्माणि भस्मसात् कुरुते तथा। न हि ज्ञानेन सदृशं पवित्रमिह विद्यते। तत्स्वयं योगसंसिद्धः कालेनात्मनि विन्दति। श्रद्धावान् लभते ज्ञानं तत्परः तेन्द्रियः ज्ञानाल्लब्ध्वा परां शान्तिम् अचिरेणाधिगच्छति। अज्ञाश्च श्रद्धाधानश्च संशयात्मविनश्यति। नायल्लोकोऽस्ति न परः न सुखं संशयात्मनः। योगसन्नस्थकर्माणं ज्ञानसञ्छिन्न संशयम् आत्मवन्तन्न कर्माणि निबध्नन्ति धनञ्जय। तस्मात् ज्ञानसम्भूतं हृतस्तं ज्ञानसीनात्मनः। चित्तैवेनं न संशयं योगम् आतिष्ठोतिष्ठ भारत। ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे चतुर्थ कृष्णार्जुनसंवादे ज्ञानकर्मसन्न्यासयोगो नाम चतुर्थोऽध्यायः। ॐ श्री परमात्मने नमः। श्रीमद्भगवद्गीता अथ पञ्चमोऽध्यायः कर्मसन्न्यासयोगः। अर्जुन उवाच। सन्न्यासं कर्मणां कृष्ण पुनर्जन्म पुनर्योगं च संशसि। योगच्छ्रेयायतयोरेकं यच्छ्रेयो यतयो रेकं तन्मे ब्रूहि सुनिश्चितम्। श्रीभगवानुवाच। सन्न्यासः कर्मयोगश्च निःश्रेयसकरावुभौ तयोस्तु कर्मसन्न्यासात् कर्मयोगो विशिष्यते। ज्ञेयः स नित्यसन्न्यासी यो न द्वेष्टि न काङ्क्षति। निर्द्वन्द्वो हि महाबाहो सुखं बन्धात् प्रमुच्यते। साङ्ख्ययोगौ पृथक् बालाः प्रवदन्ति पण्डिताः। एकमप्यास्थितः सम्यक् उभयोर्विन्दते फलम्। यत्साङ्ख्यैः प्राप्यते स्थानं तद्योगैरपि गम्यते। एकं साङ्ख्यं च योगं च यः पश्यति स पश्यति। सन्न्यासस्तु महाबाहो दुःखमाप्तु मयोगतः। योगयुक्तो मुनिर्ब्रह्म न चिरेणाधिगच्छति। योगयुक्तो विशुद्धात्मा विजितात्मा जितेन्द्रियः। सर्वभूतात्मभूतात्मा कर्म कुर्वन्नपि न लिप्यते। नैव किञ्चित् करोमीति युक्तो मन्येत तत्त्ववित्। पश्यन् शृण्वन् स्पृशन् जिघ्रन् अश्नन् गच्छन् स्वपन् श्वसन् प्रलपन् विसृजन् गृह्णन् उन्मिषन् निमिषन्नपि इन्द्रियाणीन्द्रियार्थेषु वर्तन्त इति धारयन्। ब्रह्माण्यधाय कर्माणि सङ्गं त्यक्त्वा करोति यः। लिप्यते न स पापेन पद्मपत्र विभाम्भसा। कायेन मनसा बुद्ध्या केवलैरिन्द्रियैरपि योगिनः कर्म कुर्वन्ति। सङ्गं त्यक्त्वात्म शुद्धये युक्तः कर्मफलं त्यक्त्वा शान्तिमाप्नोति नैष्ठिकीम्। अयुक्तः कर्म कारेण फले सोक्थो निबध्यते। सर्वकर्माणि मनसा सन्न्यास्यास्थे सुखौ वशी। नवद्वारे पुरे देहि नैव कर्मान् कारयन्। न कृत्स न कृत् न कृत्वं न कर्माणि लोकस्य सृजति प्रभुः। न कर्मफलसंयोगं स्वभावस्तु प्रवर्तते। न दत्ते कश्चित् पापं न चैव सुकृतौ विभुः। अज्ञानेन वृतं ज्ञानं तेन मुह्यति जन्तवः। ज्ञानेन तु ददज्ञानं येषां नाशितमात्मनः। तेषामादित्यवज्ञानं प्रकाशयति तत्परम्। तद्बुद्ध्यास्तदात्मानः तन्निष्ठास्तत्परायणाः। गच्छन्त्या पुनरावृत्तिं ज्ञाननिर्धूतकल्मषाः। विद्याविनयसम्पन्ने ब्राह्मणे कविहस्तिनि शुनि चैव श्वपाके च पण्डिताः समदर्शिनः। इहैव तैर्जितः सर्गः येषां साम्ये स्थितं मनः। निर्दोषं हि समं ब्रह्म तस्माद् ब्रह्मणि ते स्थिताः। न प्रहृष्येत् प्रियं प्राप्य न द्विजोत्प्राप्य चाप्रियं। स्थिरबुद्धिर्रससम्मूढः ब्रह्मविद् ब्रह्मणि स्थितः। ब्रह्मास्पर्शे स्वपाकस्त्वं विन्दत्यात्मनि यत्सुखं। न ब्रह्मयोगयुक्तात्मा सुखमक्षयमश्नुते। ये हि संस्पर्शजा भोगाः दुःखयो न एव ते। आद्यन्तवन्तः कौन्तेय न तेषु रमते बुधः। शक्नोति हैव यः सोढुं प्राक्शरीरविमोक्षणात्। कामः क्रोधोद्भवौ वेगं सयुक्तः स सुखी नरः। योऽन्तः सुखोऽन्तरारामः तथा ज्योतिर्रेवयः। न योगी ब्रह्मनिर्वाणं ब्रह्मभूतोऽधिगच्छति। लभन्ते ब्रह्मनिर्वाणं ऋषयः क्षीणकल्मषाः। छिन्नद्वैधायतात्मानः सर्वभूतहिते रताः। कामः क्रोधवियुक्तानां यतीनां यतचित्तसाम् यतीनां यतचित्तचेतसाम् अभितो ब्रह्मनिर्वाणं वर्तते विदितात्मनां। स्पर्शन् कृत्वा बहिर्बाह्यन् चक्षुश्चैवान्तरे। भ्रुवोः प्राणापानौ समौ कृत्वा नासभ्यन्तरचारिणौ। यतेन्द्रिय मनोबुद्धिः मुनिर्मोक्षपरायणः। विगतेच्छाभयक्रोधः यः साधमुक्त एव सः। भोक्तारयज्ञतपसां सर्वलोकमहेश्वरं। सुहृदं सर्वभूतानां जित्वा मां शान्तिमृच्छति। ॐ तत्सदिति। श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे कर्मसन्न्यासयोगो नाम पञ्चमोऽध्यायः। ॐ श्री परमात्मने नमः। श्रीमद्भगवद्गीता अथ षष्ठोऽध्यायः आत्मसंयमयोगः। श्रीभगवानुवाच अनाश्रितः कर्मफलं कार्यं कर्म करोति यः स सन्न्यासी च योगी च न निरग्निर्चाक्रियः स न निरग्निर्न च क्रिया। यं सन्न्यासमिति प्राहुः योगन्तौ विद्धि पाण्डव न ह्यसन्न्यास्तसङ्कल्पः योगी भवति कश्चन। आरुरुक्षोर्मुनिर्योगं कर्म कारणमुच्यते योगारूढस्य तस्यैव शमः कारणमुच्यते। यदा हिनेन्द्रियार्थेषु न कर्मस्वनुषज्जते सर्वसङ्कल्पसन्न्यासी योगारूढस्तदोच्यते। उद्धरेदात्मनात्मानं नात्मानमव साधयेत् आत्मैव ह्यात्मनो बन्धुः आत्मैव रिपुरात्मनः बन्धुरात्मात्मनस्तस्य येनात्मैवात्मना जितः। अनात्मनस्तु शत्रुत्वे वर्तेतात्मैव शत्रुवत्। जितात्मनः प्रशान्तस्य परमात्मा समाहितः। शीतोष्णसुखदुःखेषु तथा मानापमानयोः ज्ञानविज्ञान तृप्तात्मा कूटस्थो विजितेन्द्रियः युक्त इत्युच्यते योगी समलोष्टाश्मकाञ्चनः। सुहृन्मित्रार्युदासीन मध्यस्तद्वेष बन्धुषु साधुष्वपि च पाकेषु समबुद्धिर्विशिष्यते। योगी युञ्जीत सततम् आत्मनं रहसि स्थितः एकाकीयत चित्तात्मा निराशीरपरिग्रहः। शुचौ देशे प्रतिष्ठाप्य स्थिरमासनमात्मनः नात्युच्छ्रितन्नातिनीचं चैलाजिनकुशोत्तरं तत्रैकाग्रं मनः कृत्वा यतचित्तेन्द्रियः क्रियः उपविश्यासने युञ्ज्यात् योगमात्मा विशुद्धये। समं कार्यशिरोग्रीवं धारयन्नचलं स्थिरः सम्प्रेक्ष्य नासिकाग्रं स्वं दिशश्चानवलोकयन्। प्रशान्तात्मा विगतभीः ब्रह्मचारिव्रते स्थितः मनः संयम्यमुच्चित्तं युक्त आसीत मत्परः। युञ्जन्नेवं सदात्मानं योगी नियतमानसः शान्तिर्निर्वाणपरमां मत्संस्थामधिगच्छति। नात्यश्नस्तस्तु योगोऽस्ति न चैकान्तमनश्नतः न चातिस्वप्नशीलस्य जाग्रतो नैव चार्जुन। युक्तहारः विहारस्य यतचित्तेष्टस्य कर्मसु युक्तस्वप्नावबोधस्य योगो भवति दुःखः। यदा विनियतं चित्तम् आत्मन्येवावतिष्ठते निःस्पृहः सर्वकामेभ्यः युक्त इत्युच्यते तदा। यथा दीपो निवातस्थः नेङ्गते सोपमा स्मृता। योगिनो यतचित्तस्य। युञ्जन्तो योगमात्मनः। यत्रो परमते चित्तं निरुद्धयोगसेवया यत्र चैवात्मनात्मानं पश्यन्नात्मनि तुष्यति। सुखमात्यन्तिकय्यो यत्तत् बुद्धिग्राह्यमतीन्द्रियं वेत्ति यत्र न चैवायं स्थितश्चलति तत्त्वतः। यल्लब्ध्वा चापरल्लाभं मन्यते नाधिकं ततः। यस्मिन् स्थितो न दुःखेन गुरुणामपि विचाल्यते। तौ विद्या दुःखसंयोगवियोगयोगसंज्ञितं स निश्चयेन युक्तव्यः योगनिर्विण्णचेतसा। सङ्कल्पप्रभवान् कामान् त्यक्त सर्वान् शेषतः। मनस्सैवेन्द्रियाग्रामं विनियम्य समन्ततः। शनैः शनैरुपरमेत् बुद्ध्या धृतिगृहीतया। आत्मसंस्थं मनः कृत्वा न किञ्चिदपि चिन्तयेत्। यतो यतो निश्चरति मनश्चञ्चलमस्थिरं ततस्ततो नियम्ययत् आत्मन्येवावशन्नयेत्। प्रशान्तमनसं ह्येनं योगिनं सुखमुत्तमम् उपैति शान्तरजसं ब्रह्मभूतमकल्मषं। युञ्जन्नेवं सदात्मानं योगी विगतकल्मषः। सुखेन ब्रह्म संस्पर्शम् अत्यन्तं सुखमश्नुते। सर्वभूतस्थमात्मानं सर्वभूतानि चात्मनि ईक्षते योगयुक्तात्मा सर्वत्र समदर्शिनः। यो मां पश्यति सर्वत्र सर्वं च मयि पश्यति तस्याहं न प्रणश्यामि स च मे न प्रणश्यति। सर्वभूतस्थितै यो मां भजत्येकत्वमास्थितः। सर्वथा वर्तमानोऽपि स योगी मयि वर्तते। आत्मौपम्येन सर्वत्र समं पश्यति योऽर्जुन। सुखौ वा यदि वा दुःखं स योगी परमो मतः। अर्जुन उवाच योऽयं योगस्त्वया प्रोक्तः साम्येन मधुसूदन। एतस्याहं न पश्यामि चञ्चलत्वात् स्थितिं स्थिरां। चञ्चलं हि मनः कृष्ण प्रमाथि बलवदृढं। तस्याहं निग्रहं मन्ये वायोरिव सुदुष्करम्। श्रीभगवानुवाच असंशयं महाबाहो मनो दुर्निग्रहं चलम्। अभ्यासेन तु कौन्तेय वैराग्येन च गृह्यते। असंयतात्मना योगः दुष्प्राप इति मे मतिः। वश्यात्मना तु यतता शक्यो वाप्तुमुपायतः। अर्जुन उवाच अयति श्रद्धयोपेतः योगचलित मानसः। अप्राप्य योगसंसिद्धिं कां गतिं कृष्ण गच्छति। कच्छिन्नो भयविभ्रष्टः छिन्नभ्रवित नश्यति। अप्रतिष्ठो महाबाहो विमूढो ब्रह्मणः पतिः। एतन्मे संशयं कृष्ण छेतुमर्हस्य शेषतः। त्वदन्यः संशयस्यास्य छेत्था न ह्युपपद्यते। श्रीभगवानुवाच पार्थानैवेह नामुत्र विनाशस्तस्य विद्यते। न हि कल्याणकृत् कश्चित् दुर्गतिं तात गच्छति। प्राप्य पुण्यकृतान् लोकान् उषित्वा शाश्वतिः समाः। शुचीनां श्रीमताङ्गेः योगभ्रष्टोऽभिजायते। अथवा योगिनामेव कुले भवति धीमताम्। एतद्धि दुर्लभतरं लोके जन्म यदीदृशम्। तत्र तं बुद्धिसंयोगं लभते पौर्वदेहिकं यतते च ततो भूयः संसिद्धौ कुरु नन्दन। पूर्वाभ्यासेन तेनैव ह्रियते ह्यवशोऽपि सः। जिज्ञासुरपि योगस्य शब्दब्रह्माति वर्तते। प्रयत्नाद् यतमानस्तु योगी संशुद्ध किल्बिषः। अनेकजन्म संसिद्धः ततो याति पराङ्गतिम्। तपस्विभ्योऽधिको योगी ज्ञानिभ्योऽपि मतोऽधिकः। कर्मिभ्यश्चाधिको योगी तस्माद्योगी भवार्जुन। योगिनामपि सर्वेषां मद्गतेनान्तरात्मना श्रद्धावान् भजते यो मां समे युक्ततमो मतः। ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे आत्मसंयमयोगो नाम षष्ठोऽध्यायः। श्रीकृष्णार्पणमस्तु।